श्री शालिग्रामस्तोत्रम्। ॐ श्री गणेशाय नमः। अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमः। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो साङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला। उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। अजन्मकृतपापानां प्रायश्चित्तं य इच्छते शालिग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णुपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। आङ्लग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुनैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णोः। यो न स्नाति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना वह्नी दग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापे प्रमुच्यते। श्रीधरः शूकरं वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कुर्माङ्गैरपि चिह्नितं। गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयाम्यहम्। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामी देवस्य लक्षणं। दामोदरं तथा स्थूलं
मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगेस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथुग्वर्णस्तु दृश्यते। लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यात्री विदारेण मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेत् द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथुग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ता सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोपादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। श्रीशालिग्रामस्तोत्रम्। ॐ श्रीगणेशाय नमः। अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमः। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो साङ्गमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः अजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारी पापहारी नमोऽस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णुपादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि आङ्लग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुनैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां
विशेषतापादजलेन विष्णोः यो न स्नाति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नी दग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्ण्यमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापे प्रमुच्यते श्रीधरशूकरं वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कुर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयाम्यहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगेस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथुग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यात्री विदारेण मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेद्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथुग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ता सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोपादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामस्तोत्रम् ॐ श्रीगणेशाय नमः। अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः
नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमः। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो साङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला। उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। अजन्मकृतपापानां प्रायश्चित्तं य इच्छते शालिग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णुपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। आङ्लग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुनैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषता पादजलेन विष्णोः। यो न स्नाति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना वह्नी दग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापे प्रमुच्यते। श्रीधरशूकरं वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कुर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयाम्यहम्। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामी देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं
शूलाग्रे तूरणं ध्रुवं ललाटे शेषभोगेस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथुग्वर्णस्तु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यात्री विदारेण मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेत् द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथुग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ता सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोपादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीशालिग्रामस्तोत्रम् ॐ श्रीगणेशाय नमः। अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमः। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो साङ्गमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः अजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारी पापहारी नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णुपादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि आङ्लग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुनैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णोः यो न स्नाति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नी दग्धास्तथैव च
शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्ण्यमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलात्तले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापे प्रमुच्यते श्रीधरशूकरं वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कुर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयाम्यहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तूरणं ध्रुवं। ललाटे शेषभोगेस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथुग्वर्णस्तु दृश्यते। लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यात्री विदारेण मरणं ध्रुवं। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः। तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेद्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथुग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ता सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोपादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। श्रीशालिग्रामस्तोत्रम्। ॐ श्रीगणेशाय नमः। अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश
देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमः। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो साङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला। उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। अजन्मकृतपापानां प्रायश्चित्तं य इच्छते शालिग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णुपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। आङ्लग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुनैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णोः। यो न स्नाति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्नी दग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापे प्रमुच्यते। श्रीधरशूकरं वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कुर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयाम्यहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं। ललाटे शेषभोगेस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे
कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथुग्वर्णस्तु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यात्री विदारेण मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेद्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथुग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ता सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोपादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्